लक्ष्मी निवास निलयन विलीन विलयन निधाय हृदिवीरम आत्मानुशासनमहं वक्षे मोक्षाय भव्यानां दुःखाद् बिभेषि नितराम् अभिवाञ्छति सुखमतोऽहमप्यात्मन् दुःखापहारि सुखकर मनुशास्मि तवानुमतमेव यद्यपि कदाचिदस्मिन् विपाकमधुरं तथापि कटु किञ्चित् त्वन्तस्मान् मा भैषीर्यथातरो भैषजादुग्रात् जनघनाश्च वाचाला सुलभास्युर्भृतोत्थिता दुर्लभाह्यन्तरार्दास्ते जगदभ्यूजिहीर्षिवः प्राज्यः प्राप्तसमस्तशास्त्रहृदयः प्रव्यक्तलोकस्थिति प्रासाशा प्रतिभापरः प्रशमवान् प्रागेव द्रष्टोत्तर प्राया प्रश्नसः प्रभु परमनो हारि परानिन्दया ब्रूयात् धर्मकथाङ्गणी गुणनिधिः प्रस्पष्टमिष्टाक्षरः श्रुतमविकलन् शुद्धाव्रतिः परप्रतिबोधने परिणतोरुद्योगो मार्गप्रवर्तन सद्विधौ बुधनुतिरनुत्सेको लोकज्यता मृदुता स्पृहा यत्प्रतिगुणा यस्मिन्नन्ये च सोऽस्तु गुरुः सतां भव्यं किङ्कुशलं ममेति विमशन् दुःखाद्रशं भीतवान् सौख्येशी श्रवणादिबुद्धिविभवा श्रुत्वा विचार्य स्फुटं धर्मं शर्मकरं दयागुणमयं युक्तागमाभ्यां स्थितं गृह्णन् धर्मकथां श्रुतावधिकृतः शास्यो निरस्ताग्रह पापात् दुःखं धर्मात् सुखमिति सर्वजन सुप्रसिद्धमिदं तस्माद् विहाय पापं चरतु सुखार्ति सदा धर्मं निर्वह प्रेप्सति सत्सुखाप्तिमचिरात् सा सर्वकर्मक्षयात् सद्वृत्तात् स च तच्च बोधनीयतं सोऽप्यागमात् सश्रुते सा चाप्तात् स च सर्वदोषरहितो रागादयस्त्यप्यत तन्युक्त्या सुविचार्य सर्वसुखदं सन्ताश्रयं तुष्येये श्रद्धानन्दविधं त्रिधा दशविधं मोड्याद्यपूर्णं सदा संवेगादिविवर्धितं भवहरं त्यज्ञानशुद्धिप्रदं निश्चिनिवर्णवसप्ततत्त्वमचलप्रासादमारोहतान् सोपानं प्रथमं विने विदुषा माध्येयमाराधना आज्ञामार्गसमुद्भव उपदेशात् सूत्रबीजसंक्षेपाविस्तारार्थाभ्यां भव मौपरुमावादिगाणञ्च आज्ञा सम्यक्त्वमुक्तं यदुत विरचितं वीतरागाद्यैव त्यक्तग्रन्थप्रपञ्चं शिवममृतपथं श्रद्धन्मोहशन्ते मार्गश्रद्धानमाहुः पुरुषवरपुराणोपदेशोपजाता या संज्ञानागमाभ्यप्रसृतिभिरुपदेशादिरादेशि दृष्टिः आकर्ण्याचार्यसूत्रं मुनिचरणविदे सूचनं श्रद्धानः सुक्तासौ सूत्रदृष्टि दुरधिगमगतेरर्थसार्थस्य बीजै इष्टिज्जातोपलब्धे रसमशमवशात् बीजदृष्टिपदार्थान् संक्षेपेण बुद्ध्वा रुचिमुपगतवान् साधु संक्षेपदृष्टिः यः श्रुत्वा द्वादशाङ्गी कृतरुचिरत्तं विद्धि विस्तारदृष्टिं संजातार्थात् कुतश्चित् प्रवचनवचनान्यन्तरेणार्थदृष्टि दृष्टिसङ्गाङ्गबाह्यप्रवचनमवगाह्योत्थिता यावगाढा केवल्यालोकितार्थे रुचिरिः परमावादिगाढेतिरूढा श्रमबोधवृत्ततप्सां पाषाणस्येव गौरवं पुंसः पूज्यं महामणेरिव तदेव सम्यक् संयुक्तं मिथ्यात्वातङ्कवतो हितायतप्राप्तिनाप्तिमुग्धस्य अलस्येव तवेयं सुकुमारेव क्रिया क्रियते विषयविषमासनोत्थित मोहज्जर्जनिततीव्रतृष्णस्य निशक्तिकस्य भवतः प्रायः पेयाद्युपक्रमाश्रेयान् सुखितस्य दुःखितस्य च संसारे धर्मे एव तव कार्या सुखितस्य तद्विवृद्ध्यै दुःखभुजस्तदुपघाताय धर्मारामतरूणां फलानि सर्वेन्द्रियार्थसौख्यानि रक्षितास्तस्तान्यच्चिनु यैस्तैरुपायस्त्वं धर्मः सुखस्य हेतुर्न विराधका स्वकार्यस्य तस्मात् सुखभङ्गभिया मा भूधर्मस्वविमुखस्त्वं धर्मादवाप्तविभो धर्मं प्रतिपाल्य भोगमनुभवतु बीजादवाप्तधान्य कृषिवलस्तस्य बीजमेव संकल्प्यं कल्पवृक्षस्य चिन्त्यं चिन्तामणिरपि असंकल्प्यमसिञ्चिन्त्यं फलं धर्मादवाप्यते परिणाममेव कारणमाहु खलु पुण्यपापयो प्राज्ञा तस्मात् पापापचया पुण्योपचयश्च सुविधेयः तत्त्वा धर्मविघातं विषयसुखान्यनुभवन्ति ये मोहात् आचिद्य तरुन्मूलात् फलानि गृह्णन्ति ते पापा कर्तृत्वहेतुकर्तृत्वानुमते स्मरणचरणवचनेषु सर्वताभिगम्यः स कथं धर्मो न संग्राह्य धर्मो बसेन मनसि यावदलं सतावद्धन्तान् हन्तुरपि पश्य गते तस्मिन् द्रष्टा परस्परहतिर्जनकात्मजानान् रक्षा ततोऽस्य जगता खलु धर्म एव न सुखानुभावात् पापं तद्हेतुघातकारकारम्भात् नाजीर्णमिष्टानान्ननुतन्मात्रादिक्रमणात् अप्येतन मृग्यादिकं यदि तव प्रत्यक्ष दुःखास्पदं पापैराचरितं पुरातिभेदं सौख्याय संकल्पित संकल्पं तमनुज्झितेन्द्रिय सुखैरा सेविते दीदने धर्मे कर्मणि किं करोति न भवान् लोकद्वयस्येयसि भीतिमूर्तिगतत्राणा निर्दोषा देहवित्तका दन्तलग्नतृणाघ्रन्थि मृगीरण्येषु का कथा यत्शून्यदेन दम्बस्ते यानितपातकादिपरिहारात् लोकद्वयहितमर्जय धर्मार्थयश सुखायार्थं पुण्यं कुरुष्व कृतपुण्यमनिदृशोऽपि नोपद्रवोऽपि भवति प्रभवेच्च भूते संतापयन् जगदशेषमशीतरश्मिः पद्मेषु पश्य विदधाति विकासलक्ष्मीं नेता यस्य बृहस्पतिः प्रहरणं वज्रं सुरासेनिका स्वर्गो दुर्गमनुग्रह खलु हरैरे रावणो वारण त्याश्चर्यबलान्वितोऽपि बलिभग्नः परैः संगरै तद्व्यक्तन्ननुदैवमेव शरणं दिग्दिग्वृथा पौरुषं भर्तारः कुलपर्वता इव भुवो मोहं विहाय स्वयं रत्नानां निधियापयोधैव व्यावृत्तवित्यस्पृह स्पृष्टाकैरपि नो नभो विभूतया विश्वस्य विश्रान्तये सन्त्यद्यापि चरन्तनान्तिकचरा सन्ताः कियन्तोऽप्यमी पिता पुत्रं पुत्र पितरमभिसन्धाय बहुधा विमोहादिहेते सुखलभमवाप्तुं नृपपदं भो मुग्धो लोको मृतिजनं दष्टान्तर्गतो न पश्यत्यंश्रान्तं तनुमपहरन्तं यममम् अन्धादयं महानन्दो विषयान्धीकृतेक्षणः चक्षुषन्धो न जानाति विषयान्धो न केनचित् आशागर्तः प्रतिप्राणी यस्मिन् विश्वमणुपमं कस्य कियं कियदायाति वृथा वो विशेषिता आयुः श्रीवपुरादिकं यदि भवेत् पुण्यं पुरोपार्जितं स्यात् सर्वन्न भवेन्न तच्च नितरा मायासितेऽप्यात्मनि इत्यार्यासु विचारकार्य कुशला कार्यत्रमन्दोद्यमा द्रागागामि भवार्थमेव सततं प्रीत्यायतन्तेतरां कः स्वादो विश्वेश्वसु कटुविषप्रख्येष्वलं दुःखिन यान्नन्वेष्टुमिव त्वया शुचिकृतं येनाभिमानामृतम् आज्ञातं कर्णैर्मना प्रणतिभिः पित्तज्वराभिष्टवत् कष्टं रागरसैः सुधिस्त्वमपि सन् व्यत्यासिता स्वादनः अनिवृत्तिर्जगत् सर्वं मुखादवशिनष्टि यत् तस्याशक्तितो भोक्तुं वितनोर्भानुसोमवत् तां राज्यं कथमप्यपाप्य सुचिरा संसारसारं पुनः तत्यक्त्वेव यतिक्षिति स्वरवरा प्राप्ताश्रियं सा स्वतीं त्वं प्रागेव परिग्रहान् परिहर त्याज्यान् गृहीत्वापि ते मा भूतमौदिकमोदकव्यतिकरन् सम्पाद्य हास्यास्पदं सर्वं धर्ममयं क्वचिदपि प्राणेन पापात्मकं पापे यत्तद्वैवत् करोति चरितं प्रज्ञाधनानामपि तस्मादेश तदन्धरज्जुवलनं स्नानं गजस्याथ मत्तोन्मत्तविचेष्टितं नहि हितो गेहाश्रमः सर्वथा पृष्टोक्त्वाब्नपति निषेव्य बहुशो भ्रान्तापनिम्भो निधौ किं कृष्णासि सुखार्थमत्र सुचिरं हा कष्टमज्ञानता तेलन्तं सिकता स्वयं रज्ञसे वाञ्छेद्विषात् जीवितुं ननुवाशाग्रहनिग्रहात् तव सुखं नाज्ञातमे तत्त्वया आशाहुताशनग्रस्त वस्तुच्चैर्वंशजाञ्जना अखिलेति सुखच्छायां दुःखघर्मापनोदिनः खातेभ्यास जलाशय
जलाशया जनिशिला प्रारब्ध निर्वाहिणा यो भेदिरसातला बदितता तच्छात्सुतुच्छं किल क्षारम्बार्युद्गात् तदपि उपहतं पूतिक्रमिश्रेणिभिः शुष्कं तच्च पिपासितोऽस्य सहसा कष्टं विधेश्चेष्टितं शुद्धिर्धने विवर्धन्ते सतामपि न सम्पदा न हि स्वच्छं भुवि पूर्णा कदाचिदपि सिन्धवा अधर्मो यत्र नाधर्मस् तत्सुखं यत्र नासुखं तज्ज्ञानं यत्र नाज्ञानं सागतिर्यत्र नागति अर्थादिभिर्विषयलोलविचारशून्य क्लिशनासि यन्मुहुरिहार्थ परिग्रहार्थं तच्चेष्टितं यदि सकृत्परलोकबुद्ध्या न प्राप्यते ननु पुनर्जननादिदुःखं सङ्कल्पेदमनिष्टमिष्टमिदमित्यज्ञातयाथात्मको बाह्ये वस्तुनि किं पृथैव गमयस्यासज्जकालं मुहुः अन्तः शान्तिमुपेहि यावदय प्राप्तान्तकप्रस्फुर ज्वालाभीषणजाठरानलमुखे भस्मी भवेन्नो भवान् अयातोऽस्यति दूरमङ्गपर्वा नासासरित् प्रेरिता किन्नावेशि ननु त्वमेव नितरा मेनान्तरीतुं क्षमः आतन्त्रं व्रजयासि तीरमचिरान्नो चेद् दुरन्तान्तकं ग्राह्यभ्यात् गभीरवक्त्रविषमे मध्ये भवाब्धिर्भवे स्वाध्यादयदुज्जितं विषयैर्व्यावृत्तकौतूहलैस्तद्भूयोऽप्यभिकुत्सयन्नभिलसस्य प्राप्य पूर्वं यथा जन्तु किं तव शान्तिरस्ति न भवान् यावद्दुराशामिम मंह संहति वीरवैरि प्रतिना श्रीवैजयन्तीं हरेत् भङ्क्त्वा भावि भवांश्च भोगि विषमान् भोगान् भुभुक्षुर्वशं मृत्वापि स्वयमस्तभीतिकरुणा सर्वान् जिघांसुर्मुदा यद्यत् साधु विगर्हितं हतमतिस्तस्यैव धिक्कामुका कामक्रोधमहाग्रहा हितमना किं न कुर्यात् जनः सूयस्य जनीयः स एव दिवशो ह्यस्तस्य सम्पद्यते स्थिर्यन्नाम न कस्यचित् जगदिदं कालानिलोन्मूलितं भ्रातर्भ्रान्तिमपास्य पश्यशितरां प्रत्यक्षमक्ष्णोर्न किं येनात्रैव मुहुर्मुहुर्बहुतरं बद्धस्प्रभो भ्राम्यसि संसारे नरकादिषु स्मृतिपथेऽप्युद्वेगकारिण्यलं दुःखानि प्रतिसेवितानि भवता तान्येवमेवासतां तत्तावत् स्मरस्मरस्मित्सिता पाङ्गैरनङ्गायुधैर्वामानां हिं दग्धमुग्धतरुवत् यत् प्राप्तवान् निर्धनः उत्पन्नोऽस्यसि दोषधातुमलवद्देहोऽसि कोपादिवान् सादिव्याधिरसि प्रहीणचरितो सस्यात्मनो वञ्चका मृत्युव्यात्तमुखान्तरोऽसि जलसाग्रस्तोऽसि जन्मिन् वृथा किं मत्तोऽस्यसि किं हितारिरहिते किं वासि बद्धस्रः उग्रग्रीष्मकठोरघर्मकिरणस्फुर्जगद्गवस्थितप्रभै सन्तप्तः सकलेन्द्रियैर्वैमहो संवृद्धतृष्णो जन अप्राप्याभिमतं विवेकविमुखः पापप्रयासाकुलस्तो योपान्तदुरन्तकर्दमगतः क्षीणोक्षवत् क्लिश्यते लब्धेन्दनो ज्वलत्यग्निः प्रशाम्यति निरिन्धनः ज्वलत्यभयथाप्युच्चैरहो मोहाग्निरुत्कटः किं मर्मण्यभिनन्यभीकरतरो कर्मगर्मुद्गणा किं दुःखज्वलनावली विलसितैर्नालेडिदेहश्चिरं किं गर्जधियं तु भैरवरवान्नाकर्णयन् निर्णयन् येनायं न जहाति मोहविहितां निद्रामभद्राञ्जनः तादात्म्यं तनुभिः सदानुभवनं पाकस्य दुष्कर्मणो व्यापारः समयं प्रतिप्रतिभिर्गाणं स्वयं वन्दनं निद्रा विश्रमणं मृते प्रतिभयं सस्वन्मृतेश्च ध्रुवं जन्मिन् जन्मनि ते तथापि रमसे तत्रैव चित्रं महत् स्थिस्तूलतुलाकलापघटितं नद्धं निरस्नायुभेश्चर्माच्छादितमस्रसान्दपिशितैर्लिप्तं सुगुप्तं खलैः कर्मारातिभिरायुरुद्गनिगला लग्नं शरीरालयं कारागारमवेहिते हतमते प्रीतिं वृथा मा कृथा शरणं वो बन्धमूलं चिरपरिचितदारा द्वारमापद्ग्रहाणां परिमशतपुत्रा शत्रुवा सर्वमेतत् त्यजत भजत धर्मं निर्मलं शर्मकामा तत्कृत्यं किमिहेन्दनेर्विधनैराशाग्निसन्दुक्षणैः सम्बन्धेन किमङ्गशश्वदशुभैः सम्बन्धिभिर्बन्धुभिः किं मोहाहि महाबिलेन सदृशा देहेन गेहेन वा देहिनि याहि सुखायते सममं मागाः प्रमादं मुधा आदावेव महाबलैरविचलं पट्टेन बद्धा स्वयं रक्षाध्यक्षभुजासि पञ्जर्वृता अमन्तसंरक्षिता लक्ष्मीर्दीपशिखोपमा क्षितिमतां हा पश्यतान् नश्यति प्रायः पातितचामरा निलहते वान्यत्र काशानणां तो भयाग्रबातारी दारुदरगकीटवत् जन्म मृत्यु समाश्लिष्टे शरीरे बत सीदसि नेत्रादीश्वरचोदिता सकलुषो रूपादिवेश्वाय किं प्रेष्यासीदसि कुत्सितव्यतिकरैरङ्हास्यलं रङ्गयन् नीत्वातानि भुजस्यतामकलुषो विश्वं प्रसज्यात्मवान् नात्मानं घिनुसत्सुखी धुतरजा सदवृत्तिभिर्निवृत अर्थिनो धनमप्राप्य धनिनोऽप्यभितप्तितः कृष्णन् सर्वेऽपि सीदन्ति परमेखा सुखी सुखी परायत्तात् सुखात् दुःखं स्वायत्तं केवलं वरम् अन्यथा सुखी नामानः अथमान् संस्तपश्विना देतत् स्वच्छन्दं विहरणमकार्पण्यमसिनं सहायै संवासं श्रुतमुपसमेकश्रमफलं मनोमन्दस्पन्दं बहिरपि चिरायाति विमृशन् न जाने कस्येयं परिणतिरुदारस्य तपसः विरतिरुतला शास्त्री चिन्ता तथा करुणापरा मतिरपि सदेकध्वन्तः प्रपञ्च विभेदिनी अंशन्तपश्चर्याचन्ते यथोक्त विधानतो भवति मेहतां नाल्पस्येदं फलं तपसो विधे उपाय कोटि दूरक्षे श्रुतस्ततायतोन्यता सर्वतः पतनप्राये काये कोऽयं तवाग्रह अवश्यं नश्वरेरेभिरायुकायादिभिर्यदि शाश्वतं पदमयाति मुधायातमवेहिते गन्तुमुच्छ्वास निःश्वासै रभ्यस्तेस सन्ततं लोकापद्गितो वाञ्छत्यात्मानमजरामरं गलत्यायुः प्राय प्रकटितघटीयन्त्रसलिलं कलाकायोप्यायुर्गतिमनुपतत्येस सततं किमस्यान्यैरन्यैर्द्वयमयमिदं जीवितमिह स्थितो भ्रान्त्या नावि स्वयमेव मनुते स्थास्नुमपुधिः श्वासाखेदजन्यत्वात् दुःखमेवात्र जीवितं तद्विरामो भविन् मृत्युर्नृणां भणपुतः सुखं जन्मतालद्रुमाज्जन्तु फलानि पृच्छत्तानदा प्राप्य मृत्युभूभागम् अन्तरे स्युकियच्चिरं क्षितिजलधिभिः संख्यातीतैर्बहिः पवनैस्त्रिभिः परिवृत्मता खेनादस्तात् खलासुरनारकान् उपरि दिवजान् मध्ये कृत्वा नरान् विधिमन्त्रिणा पतिर्पिनृणां त्रातानेको ह्यलङ्घ्यतमोऽन्तकः विज्ञातस्थानो व्यपगततनूपापमलिनः खलो राहुर्भास्वद् दशशतकराक्रान्तभुवनं स्वरन्तं भास्वन्तं किलकिलतिहा कष्टमपर परिप्राप्ते काले विलसति विधौ को हि बलवान् पादमोहमदविह्वलमेव विश्वं वेधा स्वयं गतघृणष्टकबद्ध्यथिष्टं संसारभीकरमहागहनान्तराले हन्ता निवारयतु मत्र हि कः समर्थः कदा कथं कुतः कस्मिन् नित्यतर्कः खलोऽन्तकः प्राप्नोत्येव किमित्याद्यं यतध्वं श्रेयसे बुध सामवायिकं मृत्योरेकमालोक्य कञ्चन देशं कालं विधिं हेतु निश्चिन्ता सन्तु जन्तवः अभिहितमः घोरद्वारं न किन्नरकापदा मुकुर्बतो भूया किन्ते न चेदमपाकरोत् कुशलविल्यज्ज्वालाजाले कलत्र कलेवरे कस्मे भवान् अत्र प्रीत पृथक् जन दुर्लभे व्यापदपर्वमयं विराम विरसं मूलेप्य भोगोचितं विश्वक्षुच्छतपातकुष्ठकुथिता दुर्ग्राम ऐश्छिद्रितं मानुष्यं गुणभक्षितेक्षु सदृशं नामेकरम्यं पुनः निस्सारं परलोकबीजमचिरात् प्रत्येह सारी कुरु सुप्तो मरणाशङ्का प्रबुद्धो जीवितोत्सवं प्रत्यहं जनयत्येष स्थितकाये कियच्चिरं सत्यं वदातु यदि जन्मनि बन्धकृत्य माप्तं तया किमपि
बन्धुजनाध्यतार्थम् एतावदेव परमस्तिमृतस्य पश्चात् सम्भूय कायमहितं तव भस्मयन्ति जन्म संतान संपादि विवाहादि विधायिन स्वापरेस्य सकृत् प्राणहारिणो न परे परे रेधनिन्दन संभारे प्रक्षिप्यासाहुतासने ज्वलन्तं मन्यते भ्रान्ता शान्तं सन्दुक्षणे क्षणे फलितच्छलेन देहान् निर्गच्छति शुद्धिरेव तव बुद्धे कथमेव परलोकार्थं जरीवराकस्तदा स्मरति इष्टार्थोद्यतवाप्त तद्भव सुखे चारंवसी प्रस्फुरन् नाना मानस दुःख बाडवशिखा सन्दीप्तिताभ्यन्तरे मृत्युत्पत्ति जरा तरंग चपले संसार घोरार्णवे मोहग्राह विदारितास्य विवरा दूरे चरा दुर्लभा व्युच्छनैः सुपरिकरैर्लालिता लोलरम्ये श्यामाङ्गीनां नयनकमले रचिता यौवनान्तं धन्योऽसि त्वं यदि तनुर्यं लब्धबोधैर्मृगीभिर्धारण्ये स्थलकमलिनी शङ्कया लोक्यते ते बाल्ये व्यसि न किञ्चिदप्य परिपूर्णाङ्गो हितं वाहितं कामन्दा खलु कामिनी द्रुमघने भ्राम्यन्वने यौवने तद्धे वृद्धदशादितं पशुपशु कृष्णासि कृष्यादिभिर्वार्धक्यैर्धमृतः क्वजन्म फलिते धर्मो भवेन् निर्मलः बाल्येऽस्मिन् यदनेन ते विरचितं स्मर्तुं च तन्नोचितं मध्ये चापि धनाजनव्यतिकरैस्तन्नास्ति यन्नार्पितं वार्धक्ये कवि भूयदन्तदलनाद्यच्चेष्टितं निष्ठुरं पश्चाद्याविधिर्वशेन चलितुं वञ्चस्य हो दुर्मते अश्रोत्रीव तिरस्कृता परतिरस्कारस्तुतीनां श्रुति चक्षुर्वीक्षितुमक्षमं तव दशा दूष्याभिमान्यं गतं भित्तेवाभिमुखान्त कादतितरां कायोपेयं कम्पते निष्कम्पस्तमहो प्रदीप्तभवने प्यासे जरा जर्जरे कि परिचते स्वज्ञा नवे भवेत् प्रीतिरीतिः जनवादः त्वं किमिति मृषा कुरुषे दोषाशक्तो गुणेश्वरता सेर्नभुक्तमतिकर्कशमम्भसापि नो सङ्गतं दिनविकासि सरोजमित्थं नालोकितं मधुकरेण मृतं रथैव प्रायः कुतो व्यसनिनां स्वहिते विवेकः प्रज्येव दुर्लभा सुष्ठुर्दुर्लभासान्यजन्मने तां प्राप्ये प्रमाद्यन्ति तेषोच्चाः खलु धीमतां लोकाधिपाचिति भुजो भुवि येन जाता तस्मिन् विदो सतिः सर्वजनप्रसिद्धे सोच्यन्तदेव यदिनी स्पृहणीय वीर्यास्तेषां बुधाश्च बत किङ्करतां प्रयान्ति यस्मिन्नस्ति स भूभृतो धृतमः वंशः प्रदेशः परः विद्यापारमिता दतोन्नतिघना मूर्नाधीयन्ते श्रिये भूयांस्तस्य भुजङ्गदुर्गमतमो मार्गो निराशस्ततो व्यक्तं वक्तुमयुक्तमार्य महतां सर्वार्थसाक्षात्कृतः शरीरेऽस्मिन् सर्वा शुचिनि बहुदुःखेऽपि निवसन् व्यरंसीनो नैव प्रथयति जनः प्रीतिमधिकाम् इदं दृष्ट्वाप्यस्माद् विरमितुमेनं च यतते यतिर्याताख्याने परहिते रतिं पश्य महता इत्थं तथेपि बहुना किमुदीरितेन भूयस्वैव ननु जन्मनि भुक्तमुक्तम् एतावदेव कथितं तव सङ्कलय्य सर्वापदां पदमिदं जननं जनानाम् अन्तर्वन्तं वदन विवरे श्रुतशाता प्रतीक्षन् कर्मायत्ता सुचिरमुदरा वस्करे वृद्धगृध्या निष्पन्दात्मा क्रमिसचरो जन्मनि क्लेशु भीतो मन्ये जन्मिन्नपि च मरणात् तन्निमित्तं बिभेषि अजाकृपाणीय मनुष्ठितं त्वया विकल्पमुग्धेन भवादितः पुरा यतत्र किञ्चित् सुखरूपमाप्यते तदार्य विद्यन्तकवर्तकीयम् आकष्टमिष्टवनिताभिरकाण्ड एव चण्डो विखण्डयति पण्डितमानिनोऽपि पश्चाद्भुतं तदपि धीरतया सहन्ते दग्धुं तपोग्निभिरमुन्न समुत्सहन्ते अर्थेभ्यस्तृणवद्विचिन्त्य विषयान् कश्चित् चियं दत्तवान् पापान्तामवतर्पिणी विगणयन्नादात्परस्त्यक्तवान् प्रागेवाकुशलं ब्रह्मस्य सुभगोऽप्यन्यहो न परिग्रही देते ते विदितोत्तरोत्तरवरा सर्वोत्तमास्त्यागिनः विरज्य सम्पदा सन्तस्तजन्ति किमिहाद्भुतं मा बमीत् किं जुगुप्सावान् सुभुक्तमपि भोजनं श्रियन्तजञ्जडः शोकन् विस्मयन् सात्विकः सतां करोति तत्त्वविचित्रं न शोकं न च विस्मयं ब्रह्मश्चुच्चिर्गर्भात् प्रभृतिमिति पर्यन्तमखिलं मुधापि तत्क्लेशः शुचिभयनिकाराद्य बहुलं बुधेस्त्याज्यं त्याग्याद् यदि भवति मुक्तिश्च जडति सकस्त्यक्तुन्नालङ्खलजनसमायोग सदृशं उपोदरागादिविचेष्टितैफलं त्वयापि भूयो जननादिलक्षणं प्रीतिः भव्यप्रतिलोम वृत्तिभिर्ध्रुवं फलं प्राप्यसि तद्विलक्षणं दयादमस्त्याग समाधि सन्तते पतिप्रयाहि प्रगुणं प्रयत्नवान् नयत्यवस्यं वचसामगोचरं विकल्पदूरं परमं किमप्यसौ विज्ञाननिहितमोहं कुटिप्रवेशो विशुद्धकायमिव त्यागा परिग्रहाणामवश्यमजरामरं कुरुते अभुक्तापि परित्यागात् सोच्छिष्टं विश्वमाशितं येन चित्रं नमस्तस्मै कुमार ब्रह्मचारिणे किञ्चिनोः मिथ्यासौ त्रैलोक्याधिपतिर्भवे योगी गम्यन्तवं प्रोक्तं रहस्यं परमात्मना दुर्लभमशुद्धमप्सुखमविदित मृत्समयमल्पपरमायुमानुस्मिहेव तपो मुक्तिस्तप्सैव तत्तपः कार्यम् आराध्यो भगवान् जगत्त्रयगुरुर्वृत्ति सतां सम्मता क्लेशस्तच्चरणस्मृति क्षतिरपि प्रपक्षयः कर्मणां साध्यं सिद्धिसुखं कियान् परिमितः कालो मनः साधनं सम्यक् चेतसि चिन्तयन्तु विधुरं किं वा समाधौ बुधा द्रविणपत्नप्रात्मना सुखं किमिहेक्षते किमपि किमियं कामव्याधा खलीकुरुते खल क्षणमपि किं स्रष्टुं सक्ता परा भवपांसवः वदत्तप्सोऽप्यन्यत्र मन्यं समीहित साधनं इहेव सहजान् रिपुं विजयते प्रकोपादिकान् गुणा परिणमन्ति यान् सुभिरप्ययं वाञ्छति पुरश्च पुरुषार्थसिद्धिरचरात् स्वयं यायिनी नरो नरमते कथं तप्सितापसंहारिणी तपोवल्यां देह समुपचित पुण्यार्जित फल शलाड्वग्रे यस्य प्रसवेव कालेन गलिता व्यशुष्यच्चायुष्यं शलिलमिव संरक्षितपया सधन्या सन्न्यासा हुतभुजि समाधान चरमम् अमी प्ररूढ वैराग्यास्तनूमप्यनुपालयत् तपस्यन्ति चिरन्तद्धि ज्ञातं जानस्य वैभवम् अनार्धमपि देहेन साहचर्यं सहेतका यदि प्रकोष्ठमादाय न स्यात् बोधो निरोधक मस्तं साम्राज्यं तृणमिव परित्यज्य भगवान् तपस्यन् निर्माण क्षुदितैव दीनः परग्रहान् लाटद्भिक्षार्थी स्वयमलभमानोऽपि सुचिरं न षोडभ्यं किं वा परमिः परैकार्यवसत पुरा गर्वादिन्द्रो मुकुलितकरा किङ्करेव स्वयं स्रष्टा स्रष्टे पतिरथ निधीनान् निजसुता क्षुदित्वासनमासान् सकिलपुरप्याट जगति महोकेनाप्यस्मिन् विलसितमलङ्घ्यं हतविदे प्राक्प्रकाशप्रधानः स्यात् प्रदीप इव संयमी पश्चात्तापप्रकाशाभ्यां भास्वानिभिः भासतां भूत्वा दीप्तमोधीमान् ज्ञानचारित्रभास्वर स्वयमन्यं भासयत्येस्य प्रोद्भमत्कर्मकज्जलं अशुवाच्छुमायाता शुद्धा स्यादय मागमात् रवेरप्राप्तसन्धस्य तमसो नासमुद्गमः विदूततमसो रागस्तपः श्रुतिनिबन्धन सन्ध्यारागे वार्कस्य जन्तोरभ्युदयाय स व्याहाय व्याप्तमालोकं पुरस्कृत्य पुनस्तमः रविबदरागमागच्छन् पातालतलमृच्छति ज्ञानं यत्र पुरस्सरं सहचरी लज्जातपः संबलं चारित्रं शिविकानिवेशनुभव स्वर्गो गुणारक्षका पन्थाश्चाप्रगुणं समाम्बु बहुला छायातदया भावना ज्ञानं तं मुनिमापयेदभिमतं स्थानं विना विप्लवै मिथ्या दृष्टिविषान् वदन्ति फणिनो दृष्टं तदा सुस्फुटं यासामर्थविलोकनेरपि जगद्दन्दय्यते सर्वतः आस्त्वय्येव विलोमवर्तिनि भृशं भ्राम्यन्ति बद्धकृतः स्त्रीरूपेण विषं हि केवलमतस्तद्गोचरम् आस्मगाः क्रुद्धा प्राणहरा भवन्ति भुजगाष्टं वैव काले क्वचित् तेषामौषधयश्च सन्ति बहवः सद्यो विषभ्युच्छिता
अन्यो स्त्री भुजगा भुरेह च मोह क्रुद्धा प्रसन्नास्तथा योगीन्द्रानपि तन्निरोषधविषा द्रष्टाश्च दृष्ट्वापि च एतामुत्तमनायिकामभिजना वर्जा जगत्प्रेयसीं श्रीललनां गुणप्रणयिनीं गन्तुं तवेच्छा यदि अन्तं संस्कुरु वर्जया यवनिता वार्तामपि प्रस्फुटं तस्यामेव रतिं तनस्सु नितरां प्रायेण सेर्षा स्त्रियाः जनश्रीलैर्हसुच्छैस्तरङ्गोदरै बदनकमलैर्बाह्ये रम्या स्त्रियाः सरसी सम इहि वैवः प्रस्थप्रज्यास्तटे पिपिपासवो विषयविषमग्राहग्रस्ताः पुनर्न समुद्गताः पापिष्ठैर्जगति विधितमभिता प्रज्वाल्यरागानलं क्रुद्धैरिन्द्रियलुब्धकैर्भयप्रदैः सन्त्रास्तिताः सर्वतः अन्ते ते शरणेषिणो जनमृगा स्त्रीछद्मना निर्मितं घातस्थानमुपाश्रयन्ति मदनव्याधाधिपस्याकुलाः अपत्रपतपौनिना भयजुगुप्सयोरास्पदं शरीरमिदमर्ददग्धशववन्न किं पश्यसि वृथा व्रजसि किं रतिन्ननु च भीषयस्यातुरो निसर्गतरला स्त्रियस्त्वदीयता स्फुटं बिभ्यति कुतुङ्गसङ्गतकुचाचलदुर्गदूर माराद्वलित्रयसरिद्विषमावतारं रोमावलीकुसृतिमार्गमनङ्गमूढा कान्ताकटिविवरमित्यनकेत्रखिन्नाः वर्चोग्रहं विषयिणां मदनायुधस्य नाडीव्रणं विषमनिर्वृतिपर्वतस्य प्रच्छन्नपादुकमनङ्गमहाहिरन्ध्र माहुर्बुधा जगनरन्ध्रमदसुदन्त्या अध्यास्यापि तपोवनं वदपरे नारीकटिकोटरे व्याकृष्टा विषयै पतन्ति करिणा कूटावपाते यथा प्रोचे प्रीतिकरिं जनस्य जननीं प्राग्जन्मभूमि च यो व्यक्तं तस्य दुरात्मनो दुर्दितैर्मन्ये जगद्वञ्चितं कण्ठस्थाकालकूटोऽपि शम्भो किमपि नाकरोत् सोऽपि दन्दय्यते स्त्रीभिः स्त्रियो हि विषमं विषं तव युवति शरीरे सर्वदोषेकपात्रे रतिरमृतमयूखाद्यर्थसाधर्म्यतश्चेत् ननुसुचिसुवेषु प्रीतिरेष्वेव साध्वी मदनमधुमधान्दे प्रायशः को विवेकः प्रियामनुभवत् स्वयं भवति कातरं केवलं परेष्वनुभवत् सुतां विषयेषु स्फुटं लादते मनो ननो नपंसकत्वति न शब्दतश्चार्थतः सुधी कथमनेन सन्नुभयथा पुमाञ्जीयते राज्यं सौजन्ययुक्तं श्रुत वधुरुतपः पूज्यमत्रापि अस्मात् त्यक्त्वा राज्यं तपस्यन् न लघुरति लघु स्यात् तपः प्रोह्य राज्यं राज्यात् तस्मात् प्रपूज्यं तप इति मनसा लोच्यधीमानुदग्धौर्यादार्या समग्रं प्रभव भयहरं सत्तपः पापभीरु पुराशिरसि धार्यन्ते पुष्पाणि विवदेरपि पश्चात्पादोऽपि नास्त्राक्षित् किन्न कुर्यात् गुणक्षतिः हे चन्द्रमः किमिति लाञ्छनवान् भूस्त्वं तद्वान् भवे किमिति तन्मय एव नाभू किं ज्योत्स्नयामलमलं तव घोषयन्त्या स्वर्भानुवन्ननु तथा सति नासि लक्ष्य दोषान् कांश्चनतान् प्रवर्तकतया प्रच्छाद्य गच्छत्ययं साधन्तैः सहसाम्रियद्यदि गुरुः पश्चात् करोत्येष किं तस्मान्मे न गुरुर्गुरुतरान् कृत्वा लघुंश्च स्फुटं ब्रूते या सततं समीक्ष्य निपुणन् सोऽयं खलः सद्गुरुः विकासयन्ति भव्यस्य मनोमुकुलमंसवः रवेरिवारविन्दस्य कठोराश्च गुरुक्तया लोकद्वयं हितं वक्तुं श्रोतुं च सुलभः पुरा दुर्लभा कर्तुमद्यत्वे वक्तुं श्रोतुं च दुर्लभा गुणविवेकिभिर्विहितमप्यलं दूषणं भवेत् सदुपदेशवन्मतिमता मतिप्रीतैः कृतं किमपि धाष्टितास्तवनमप्यतीर्थोषितैः न तोषयति तन्मनांसि खलु कष्टमज्ञानता त्यक्तहित्वान्तरापेक्षो गुणदोषनिवन्दनौ यस्यादान परित्यागो सायैव विदुषं वरः हित्वा हिते स्थित्वा दुर्दि दुःखाय सेवृशं विपर्येतयोरेदित्वं सुखाय शिषे सुधी ये दोषांस्तेषां प्रभवन ममिभ्यो नियमिता गुणाश्चेते तेषामपि भवनमेतेभ्य इति यजस्त्याजान् हेतुं झटति हितहेतुं प्रतिभजन् स विद्वान् सद्व्रत सहि सहि निधि सौख्य यशो साधारणो सकलजन्तु सुवृद्धिनाशौ जन्मान्तरार्जित शुभा शुभकर्मयोगात् धीमांसयः सुगति साधन वृद्धिनाश तद्व्यत्ययाद् विगत धीर परोभ्यधायि कलो दण्डो नीति सचनपतिभिस्ते नृपतयो नयन्त्यत्यर्थं ते न च धर्मदोस्त्याश्रमवतां नतानामाचार्या नहि नतिरता साधुचरिता तपस्तेषु श्रीमन्मणैव जाता प्रविरला ते ये मुनिमानिनः कवलिता कान्ताकटाक्षिक्षणै रङ्गालग्न शरावसन्न हरिण प्रख्याभ्रमन्त्याकुला सन्दर्तुं विषयाटविस्थलतले स्वान्कोप्यहो न क्षमा मा प्राचीनमरुदाहताभ्रचपलैः संसर्गमे विर्भवान् गेहं गुहा परिददासि दिशो विहाय व्यानमिष्टमशनं तपसो विवृद्धिः प्राप्तागमार्थतपसन्ति गुणाः कलत्रमप्यार्थवृत्तिरस्यासि बथैव याञ्चां परमाणुः परन्नाल्पन्नवसो नामहत्परम् इति ब्रुवन्ति माद्राक्षीण्येमो दीनाभिमानिनौ याचितुर्गौरवन्दातुर्मन्ये सङ्क्रान्तमन्यथा तदवस्तु कथं स्यातामेतौ गुरुलघु तदा अधो जिगक्षवो यान्ति यूढमजिक्षवः इति स्पष्टं वदन्तौ वा नामोतलान्तयो स्वमाशासते सर्वे न स्वं तत्सर्वतर्पि यत् अर्तिवैमुख्य सम्पादि सस्वत्वा निस्वतावरम् आशाखनीरतीवा भूदगादा निधिभिश्चय सापियेन समीभूता तत्ते मानधनन्दनम् आशाखनीरगादेय मदा प्रज्जगत्रया उत्सर्प्योपसर्प्य तत्प्रस्था नहो सद्भिः समीकृता विद्विना देहस्थितैः तपांस्योपभृङ्गयन् नश्नं परैर्भक्त्या दत्तं क्वचित् कियदीच्छति तद्विनित्रान् लज्जाहेतु किलास्य महात्मन कथमहो गृह्णात्यन्यान् परिग्रह दुरग्रहान् दातारो गृहचारिणा किल धनं देयं तदत्रासनं गृह्णन्ता स्वशरीरतोऽपि विरता सर्वोपकारिच्छया लज्जेशेव मनुष्यनां पुनः कृत्वा कथं तत्फलं रागद्वेषवशी भवन्ति तदिदं चक्रेश्वरत्वं कले आमृष्टं सहजं तवत् जगति बोधाधिपत्यं तथा सौख्यं चात्मसमुद्भवं विनिहितं निर्मूलितः कर्मणा देन्या तद्विहितेस्त्वमिन्द्रिय सुखैः सन्त्रप्यसे निस्त्रप सत्त्वं यश्चिर्यातनाकदशनैर्बद्धस्थितस्तुष्यसि तृष्णाभोगेषु चेद्भिक्षु स्वल्पं स्वरेवते प्रतीक्षिपाकं किं पीत्वा पेयं भुक्तिं विनाशये निर्धनत्वं धनं येषां मृत्युरेव हि जीवितं किं करोति विदिस्तेषां सताञ्जानेकचक्षुषां जीविता साधना सा च येषां तेषां विधिर्विधि किं करोति विदिस्तेषां येषामाशा निराशिता पराङ्कोटि समारूढौ द्वावे वैस्तुति निन्दयो यस्त्यजेत् तपसे चक्रं यस्तपो विषयाशया यजतु तपसे चक्रं चक्री यतस्तपसः फलं सुखमनुपमं सुखं नित्यं ततो न तदद्भुतं यदि महच्चित्रं यत्तद्विषं विषयात्मकं पुनरपि सुधीस्त्यक्तं भोक्तुं जहाति महत्तप हय्यातलादपि तु कोऽपि भयं प्रपातात् तुङ्गात् ततः खलु विलोक्य किलात्मपीडां चित्रं त्रिलोकशिखरादपि दूरतुङ्गा तीमान् स्वयं न तपसा पतनाद्यभेति विशुद्ध्यति दुराचारा सर्वोऽपि तपसा ध्रुवं करोति मलिनं तच्च किल सर्वाधरः परः सन्तेव कौतुकशतानि जगत्सु किन्तु विस्मापकं तदलमेतदिहद्वयन्न पीत्वामृतं यदि भवन्ति विशष्टपुण्या सम्प्राप्य संयम निधिं यदि चत्यजन्ति इह विनिहत बह्वारम्भवायोरुसत्रो रूपचितनिजशक्तेर्नापराकोप्यपाय अशनशयनयानस्थानदत्तावधानः कुरुतव परिरक्षा मान्तरान् हन्तु कामः अनेकान्तात्मार्थप्रसवफलभाराति विनते वचः पर्णाकीर्णे विपुलने शाखा शतयुते समुत्तुङ्गे सम्यक्
सततमतिमूले प्रतिदिनं श्रुतस्कन्धे धीमान् रमयतु मनोमर्कटममम् तदेव तत्तद्रूपं प्राप्नुवन् विरंसति इति विश्वमनाद्यन्तं चिन्तयेत् विश्ववित् सदा एकमेकक्षणे सिद्धं द्रव्योत्पत्तिव्यात्मकम् अवादितान् यत्प्रत्ययान्यथानुपत्तितः न स्थास्नु न क्षणविनाशिन बोधमात्रं नाभावमप्रतिहतप्रतिभासरोधात् तत्त्वं प्रतिक्षण भवत्तद् तत्स्वरूपमाद्यन्तहीनमखिलञ्च तथा यथैकं ज्ञानस्वभावा स्यादात्मा स्वभावाप्तिरच्यति तस्मादच्युति माकाङ्क्षन् भावेत् ज्ञानभावनां ज्ञानमेव फलं ज्ञानेन श्लाघ्यमनस्वरम् अहो मोहस्य माहात्म्य मन्यदप्यत्र मृग्यते शास्त्राग्नो मणिबद्भव्यो विशुद्धो भाति निर्वृता अंगारवत् खलो दीप्तो मली वा भस्म वा भवेत् मुहुः प्रसारे संजानं पश्यन् भावान् यथास्थितान् प्रीत्यपीति निराकृत्य ध्यायेदध्यात्मविन्मुनिः एषणोद्वेषणे यावत् तावत् भ्रान्तिर्भवानवे आवृत्ति परिवृत्तिभ्यां जन्तोर्मन्थानुकारिण मुच्यमानेन पाशेन भ्रान्तिर्बन्धश्च मन्थवत् जन्तोस्तथा मोक्तव्यो येन भ्रान्तिरवन्दनं रागद्वेषकृताभ्यां जन्तोर्बन्धः प्रवृत्तिवृत्तिभ्यां तत्त्वज्ञानकृताभ्यां ताभ्यामेवेक्षते मोक्ष क्षानुरागबुद्धिर्गुणदोषकृता करोति खलु पापं तद्विपरीतात् पुण्यं तद्वैरैतातयोर्मोक्षं मोह बीजाद्रतिदेशो बीजान्मूलाङ्कुराविव तस्माज्ज्ञानग्निनादायन् तदेतो निर्दिदक्षुणः पुराणो गृहदोषोत्थो गम्भीरा संगतिः सरुक् त्यागजात्यादिनामो हव्रणा शुद्ध्यति रोहति शुहदा सुखयन्तः स्युर्दुःखयन्तो यदिद्विषः शुद्धोऽपि कथं स्वच्छा दुषो दुःखयितुं मृता अपरमरणे मत्वात्मीयान् अलङ्घ्यतमे रोदन् पिपतितारां स्वस्मिन् मृत्यो तथास्य जडात्मन विभयमरणे भूयासाद्यं यशः परजन्म वा कथमिति सुधीः सुखं कुर्यान् मृतेऽपि न केनचित् हाने शोकस्ततो दुःखं लाभाद्रागस्ततः सुखं तेन हानावशोकासन् सुखी स्यात् सर्वथा सुधी सुखी सुखमे हान्यत्र दुःखी दुःखं समश्नुते सुखं सकल सन्न्यासो दुःखं तस्य विपर्ययः मृत्योर्मृत्यन्तरप्राप्तिरुत्पत्तिरिह देहिनां तत्र प्रमुदितान्मन्ये पाश्चात्ये पक्षपातिनः अधीत्य सकलं श्रुतं चिरमुपास्य घोरं तपो यदीक्षसि फलं तयोर्हिलाभपूजादिकं छिनत्सि सुतपस्तरो प्रशवमेव शून्याशयः कथं समुपलप्स्यसे सुरसमस्य पक्वं फलं तथा श्रुतमधीश्वशश्वधिः लोकपङ्क्तिः विना शरीरमपि शोषय प्रतितकाय संक्लेशनै कषाय विषयद्वेषो विजयसे यथा दुर्जयान् शमं हि फलमामनन्ति मुनियस्तपः शास्त्रयो दृष्ट्वा जनं व्रजसि किं विषयाभिलासन् स्वल्पोऽप्यसो तव महज्जनयत्यनर्थं स्नेहादुपक्रमजुषो हि यथा तुरस्य दोषो निषिद्धचरणं न तथेतरस्य अहिर्भितप्रीतिः पीतं कलत्रमपि स्वयं सकृतप्रतं श्रुत्वा सद्यो जहाति जनोऽप्ययं सुहितनिर्ता साक्षाद्दोषं समीक्ष्य भवे विषय विश्वद्ग्रासाभ्यासं कथं कुरुते बुध आत्मन्यात्मविलोपनात्मचरितैरासीर्दुरात्मा चिरन् स्वात्मा सकलात्मनीन चरितैरात्मीकृतैरात्मना आत्मेत्यां परमात्मतां प्रतिपतन् प्रत्यात्मविद्यात्मक स्वात्मोत्थात्मसुखो निषीदसि लसन् नध्यात्ममध्यात्मना अनेन सुचिरं पुरा त्वं हि दासवद्वाहितस्ततो न शनसामि भक्तरसवर्जनादिक्रमै क्रमेण विलयावधि स्थिरतपो विशेषैरिदं कदर्थय शरीरकं रिपुमिवाद्यहस्तागतम् आदौ तनुर्जननमत्र हतेन्द्रियाणि काङ्क्षन्ति तानि विषयान् श्रीमाश्चमान हानि प्रयास भय पापकुयोनि दास्युर्मूलं ततस्तनुरनर्थ परम्पराणां तीरमपि पुष्णन्ति सेवन्ते विषयानपि नास्तहो दुष्करं निर्णां विषाद्वाञ्छन्ति जीवितुं तस्ततश्चत्रस्यन्तो विभावर्यां यथा मृगा वनाद्विशन्त्युपग्रामं कलौ कष्टं तपस्विनः परं गार्हस्थ्यमेवाद्य तप्सो भावी जन्मन स्व स्त्री कटाक्षलुण्टाकैर्लुप्तवैराग्यसम्पद स्वार्थं भ्रंशन् त्वमविगणयन् त्यक्तलज्जाभिमान सम्प्राप्तोऽस्मिन् परिभवसतैर्दुःखमेतत्कलत्रं नान्वेति त्वां पदमपि पदा विप्रलुब्धोऽसि भूय सख्यं साधो यदि मतिमान् मा गृहीर्विग्रहेण न कोऽप्यन्योन्येन व्रजति समवायं गुणवता गुणिकेनापि त्वं समुपगतवान् रूपिभिरसौ न ते रूपं ते यानुपव्रजसि तेषां गतमतिस्ततश्छिद्यो भिद्यो भवसि भवदुःखो भववने माता जातिः पिता मृत्युरादिव्याधि सहोद्गतो प्रान्ते जन्तोर्जरा मित्रं तथा प्यासा शरीरके शुद्धोपशेष विषयावगमोऽप्यमूर्तो आत्मन्त्वमप्यतितरां शुचीकतोऽसि मूर्तं सदा शुचि विचेतन मन्यदत्र किं वा न दूषयति दिग्दिगदं शरीरं हतोऽसि तराञ्जन्तो एनास्मिस्तव सम्प्रतं ज्ञानं कायासुचिज्ञानं तत्यागः किल साहसम् अपि रोगादिभिवृद्धिर्नायति खेदमृच्छति उडुपस्थस्य कः क्षोभा प्रवृद्धेऽपि नदीजले यातामयं प्रतिविधाय तनौ वसेद्वा नोचेत्तनु त्यजतु वा दुतैः गतिः स्यात् लग्नाग्निमावसति वह्निमपो यगेहि निर्याय वा व्रजति तत्र सुधी किमास्ते शिरस्थं भारमुत्तार्य स्कन्धे कृत्वा सुयत्नता शरीरस्थेन भारेण अज्ञानी मन्यते सुखं यावदस्ति प्रतीकारस्तावत् कुर्यात् प्रतिक्रियां तथाप्यनुक्षान्तानाम् अनुद्वेगः प्रतिक्रिया यदादाय भवेज्जन्नी त्यक्त्वा मुक्तो भविष्यति शरीरमेव तत्याज्यं किं शेषै क्षुद्रकल्पनै नयेत सर्वासु चिप्रायं शरीरमपि पूज्यताम् सोऽप्यात्मा येन न स्पृश्यो दुश्चरित्रं दिगस्तु तत् सादिराद्यो भागः स्यात् ज्ञानवृत्त्यादिरन्वितः ज्ञानादयस्तृतीयस्तु संसारेव त्रयात्मकः भागत्रयमिदं नित्यमात्मानं बन्धवर्तिनं भागद्वयात् पृथक् कर्तुं यो जानाति स तत्त्ववित् करोतु न चिरङ्घोरं तपा क्लेशासहो भवान् चित्तसाध्यान् कषायारीन् न जयेत् तदज्जता सरसियावन् निर्मलेऽप्यत्यगाधे वसति खलु कषायाग्राहचक्रं समन्तात् श्रियति गुणगणोऽयं तत्र तावद्विशङ्कं स्वयमशं विशेषैस्तान् विजेतुं यतस्व त्वा हेतुफले किलात्र सुधियास्तां सिद्धिमामुत्रिकीं वाञ्छन्ता स्वयमेव साधनतया शंसन्ति सान्तं मन ते सामाकुपिडालकेति तदिदं धिक्धिक्कले प्राभवम् एनेतेऽपि फलद्वयप्रलयना दूरं विपर्यासिता उद्युक्तस्त्वं तपस्यस्कधिकमभिभवं त्वामगच्छन् कषाय प्राभुद्बोधोऽप्यगाधो जलमिव जलदौ किन्तु दुर्लक्षमन्यै निर्व्यूढेऽपि प्रवाहे गलमिव मना निम्नदेशेष्ववस्यं मात्सर्यन्ते सतुल्यैर्भवति परवशात् दुर्जयं तज्जहिः चित्तस्थमप्यनवबुद्धिहरेण जाड्यात् कृत्वा बहिः किमपि दग्धमनङ्गबुद्ध्या घोरामवाप सहितेन कृतामवस्थां क्रोधोदयात् भवति कस्य न कार्यहानिः चक्रं विहाय निज दक्षिणबाहुसंस्थं यत्प्राव्रजन्ननु तदेव सतेन मुक्तः क्लेशं तमाप किल बाहुबली चिराय मानो मनागपि हतिं महतिं करोति सत्यं वाचि
वाचिमतो श्रुतं हृदया शौर्यं भुजे विक्रमो लक्ष्मीर्दानमनूनमर्थि निचये मार्गे गति निर्वृते येषां प्रागजनीहतेऽपि निरहङ्काराशुतेर्गोचरास् चित्तं सम्प्रतिलेशितोऽपि न गुणास्तेषां तथाप्युद्यता वसति भुवि समस्तं सापि सन्धारितान्यैर्हृदर्मुनिविष्टा सा च ते वापरस्य तदपि किल परेषां ज्ञानकोणे निलीनं हति कथमिहान्यो गर्वमात्माधिकेषु यशो मारीचीयं कनकमृगमाया मलिनितं हतोऽश्वत्थामोक्त्या प्रणैलघुरासीद्यं सुतः सकर्षणा कृष्णो भूत् कपटबहुवेषेण नितरामपि छद्माल्पं तद् विषमिव हि दुग्धस्य महतः इयं माया महागर्तान् मिथ्याघनतमो मयात् यस्मिन् लीना न लक्ष्यन्ते क्रोधादि विषमाह्य प्रच्छन्न कर्म मम कोऽपि न वित्ति धीमान् ध्वंसङ्गुणस्य महतोऽपि हिमेति मंस्था कामङ्गिलन्धवलदीदिति धौतदाहं गूढोऽप्यबोधि न विधुंसविधुं तुदहकै वनचर्वयाद धावन् देवाल्लताकुलवालधि किल जलतया लोलो बालव्रजे विचलन् स्थितः वत्साचमरस्तेन प्राणेरपि प्रवियोजितः परिणत्रशाम प्रायेणेवं विदाहि विपत्तयः विषवृत्ति संगत्यागः कषाय विनिग्रह संयम दमास्तत्त्वाभ्यासास्तपश्चरणोद्यमः निमित्मनो वृत्तिर्भक्तिर्जिनेषु दयालुता भवति कृतनः संसाराब्धेस्तटे निकटे सति यं नियम नितान्तः शान्तबाह्यान्तरात्मा परिणमित समाधि सर्वसत्त्वानुकम्पी विहितहितमिताशी क्लेशजालं समूलं दहति निहित निद्रो निश्चिताध्यात्मसारः समधिगत समस्ता सर्वसावद्य दूरा सुहित निहित चित्ता शांत सर्वप्रचारा स्वपर सफल जल्पा सर्वसंकल्प मुक्ता कतमिहि न विमुक्तेर्भाजनन्ते विमुक्ता दासत्वं विषय प्रभोर्गतवता मात्मापि येषां परस् तेषां भोगुणदोष शून्य मनसां किं तत्पुनर्नश्यति भेतव्यं भवतेव यस्य भुवन प्रद्योतिरत्नत्रयम् अम्यन्तीन्द्रियतस्कराश्च परितस्पान्तन्मुहुर्जाग्रहि रम्येषु वस्तुवनितादिषु बीतमोहो मुह्योद्वथा किमिति संयम साधनेषु धीमान् किमामय भयात् परिहत्य भुक्तिं कीटोषधिं व्रजति जातु चिदप्यजीर्णं तपः श्रुतमिति द्वयं बहिरुदीर्यरूढं यदा कृषिफलमिवालये समुपलीयते स्वात्मनि कृषिवल एवोज्झिता करणचोरबादादिभिः तदा हि मनुते यति सकृत्कृत्यतां धीरधि अष्टार्थस्य न मे किमप्यमिति ज्ञानाबले पादमु नोपेक्षस्व जगत्त्रयेकडमरं निःशेषया सादृशं पश्याम्भो निधि मप्यगाद सलिलं बाबाद्यते वाडवः क्रोडीभूत विपक्षिकस्य जगते प्राणेन शान्तिः कुतः नेहानुबद्धहृदयो ज्ञानचरित्रान्वितोऽपि न श्लाघ्य दीप एवापादयिता कज्जलमलिनस्य कार्यस्य तेरति मायातः पुनरतिमुपागता तृतीयं पदमप्राप्य बालिशो बदसीदसि तावद्दुःखाग्नि तप्तात्मा यः पिण्डासुखसीकरै निर्वासी निर्वृतां बोधौ तावत्त्वन्नान्यमज्जसि मोक्षु सम्यक्त्व सत्यङ्कार स्वसात्कृतं ज्ञानचारित साकल्य मूलेन स्वैकरे कुरु शेषमद्वैतमभोग्य भोग्यं निर्वृति वृत्त्यो परमार्थकोट्याम् अभोग भोग्यात्मविकल्प बुद्ध्या निवृत्तिमभ्यस्य तु मोक्षकाङ्क्षी निवृत्तिं भावयेद् यावन् निवृत्त्यं तद्भावता नावृत्तिर्न निवृत्तिश्च तदेव पदमव्ययम् गद्वेषौ प्रवृत्ति स्यान् निवृत्तिस्तन्निषेधनं तौ च बाह्यात् सम्बद्धौ स्मात् तांस् परित्यजेत् भावयामि भवावर्ते भावना प्रागभाविता भावे भावितानेति भवाभावाय भावना शुभाशुभे पुण्यपापे सुख दुःखे च षट्त्रयम् हितमाद्यमनुष्ठेयं शेषत्रयमथाहितं तत्रापि आद्यं परित्याज्यं शेषो नास्ता सतः स्वयं शुभं च शुद्धे त्यक्त्वान्ते प्राप्नोति परमं पदम् अस्त्यात्मास्तमितादिबन्धनगतस् तद्बन्धनान्यास्रवै ते क्रोधादिकृता प्रमादजनिता क्रोधादयस्ते व्रतात् मिथ्यात्वोपचितात् स एव समला कालादिलब्धौ क्वचित् सम्यक् पव्रत दक्षता कलुषता योगैः क्रमान्मुच्यते ममेदमहमस्येति प्रीतिरीतिर्बोधिता क्षेत्रे क्षेत्रीयते यावत् तावत् काशा तपः फले मामन्यमन्यं मां मत्वा भ्रान्तो भ्रान्तो भवार्णवे नान्योऽहमहमेवाह मन्योन्योऽहमस्ति न तो जन्मन्येनेन निबिडन् निष्पादितो वस्तुना बाह्यार्थे कृते पुरा परिणत प्रज्ञात्मना साम्प्रतं तत्तन्निधनाय साधनमभूद्वैराग्यकाष्ठास्पृशो दुर्बोधं हि तदन्यदेव विदुषा मत्प्राकृतं कौशलम् अधिकः क्वचित् आश्लेषः क्वचित् हीना क्वचित् समा क्वचित् विश्लेषे एवायं बन्धमोक्षक्रमो मतः स्य पुण्यं च पापं च निस्फलं गलते स्वयं स योगी तस्य निर्वाणं न तस्य पुनराश्रवः महातपस्तडागस्य संवृतस्य गुणं वसा मर्यादापाली बन्देल्पा मप्युपेक्षिष्टमाक्षतिं दृढकुप्तिकपाट संवृतिर्धतिभित्तिर्मति पाद संवृति यतिरल्पमपि प्रपद्यन् रन्धमकुटलेर्विकृते ग्रहाकृति स्वान्दोषान् हन्तुमुद्यक्तस्तपो वीरति दुर्धरै तानेव पोषयत्यज्यः परदोषकथासनै दोषा सर्वगुणाकरस्य महतो देवानुरोधात् क्वचित् जातो यद्यपि चन्द्रलाञ्छनसमस्तं द्रष्टुमन्दोप्यलं द्रष्टाप्नोति न तावदस्य पदवीमिन्दोकलङ्कं जगत् विश्वं पश्यति तत्प्रभा प्रकटितं किं कोऽप्यगा तत्पदं यद्यद्याचरितं पूर्वं तत्तज्ज्ञानचेष्टितं उत्तरोत्तर विज्ञानादियोगिनः प्रतिभासते अपि सुतपसा मासा बल्लिर्शिखा तरुणायते भवति मनोमूले यावन् ममत्वजलादता इति कृतधियः कच्छारम्भिश्चरन्ति निरन्तरं चिरपरिचितदेहेऽप्यस्मिन्नतीव गतस्तः क्षीरनीरवद्भेदरूपतस्तिष्ठतोरपि च देहदेहिनो भेदे एव यदि भेदवत्स्वलं वस्तु सुपदात्रिका कथा तप्तोऽहं देहसंयोगात् जलं वा नलसङ्गमात् इति देहं परित्यज्य शीतीभूताः शिवेशिनः अनादिचय समृद्धो महामोहो हृदि स्थितः सम्यक् योगेन एर्वान्तस्तेषाम् ऊर्ध्वं विशुध्यति एकेश्वरमिः कृतामभिमता वाप्तिं शरीरच्युतिं दुःखं दुष्कृतनिष्कृतिं सुखमलं संसारसौख्योज्जनं सर्वत्यागमहोत्सवव्यतिकरं प्राणं व्ययं पश्यतां किं तद्यन्न सुखायतेन सुखिना सत्यं सदा साधव आकृष्योग्रतपोबलैरुदयगो पुच्छं यदा नीयते तत्कर्मन् स्वयमागतं यदि विदा को नाम खेदस्तदा यात्यभ्यो विजिगीषुणा यदि भवेदारम्भको हि स्वयं वृद्धि प्रत्युतनेतुरप्रतिहता तद्विग्रहे कः क्षयः एकाकिता प्रतिज्ञा सकलमपि समुत्सृज्य सर्वं सहत्वात् भ्रान्त्या चिन्त्या सहायं तन्मेव सहसा लोच्य किञ्चित् सलज्जा सज्जीभूता स्वकार्यै तदपरं विधिं बन्धपल्यङ्कबन्धा ध्यायन्ति ध्वस्तमोहा गिरिगहन गुहा गुह्यगेहेन सिंहा तेषां भूषणमङ्गसङ्गतरज स्थानं शिलायास्थलं शय्या सरकरिलामहि सुविहिता गेहं गुहाद्वीपीनाम् आत्मात्मीय विकल्पभीत
मतयस् त्रुट्यत्तमो ग्रन्थया तेनो ज्ञानधना मनांसि पुनतां मुक्तिस्पृहा निस्पृहा दूरारूढ तपोनुभाव जनित ज्योति समुत्सर्पणे रन्तस्तत्त्वमदा कथमपि प्राप्यं प्रसादं गता विश्रब्दं हरिणी बिलोल नयनैरापीयमाना वने धन्यास्ते गमयन्त चिन्त्य चरिते धीराश्चिरं वासरान् तेषां बुद्धिर्लक्ष्यमाण हृदयो आसात्मनोरन्तरं गत्वोच्चैरभिधाय भेदमनियो रारान्न विश्राम्यति हेरन्तर्विनिवेशिता शमधनैर्बाडं बहिर्व्याप्तया तेषां नोत्र पवित्रयन्तु परमा पादोत्थिता पांसवः यत्प्राग्जन्मनि सञ्चितं तनुभृता कर्माशुभं वाशुभं तद्देवं तदुदीर्णादनुभवन् दुःखं सुखं वागतं कुर्याद्यः स्वमेव सोऽप्यभिमतो यस्तु योच्चित्तये सर्वारम्भ परिग्रह ग्रह परित्यागी सबन्धः सतां सुखं दुःखं वा स्यादिभिहित कर्मो दैवशात् कुतः प्रीतिस्तापा कुतीति विकल्पाद्यदि भवेत् उदासीनस्तस्य प्रगलति पुराणं नहि नवं समास्कन्दत्येष स्फुरति सुविदग्धो मणिरिव सकल विमल बोधो देहगेहे विनिर्यन् ज्वलनिव सकाष्ठन् निष्ठुरं भस्मयित्वा पुनरपि तद्भावे प्रज्वलत्वज्जलः सन् भवति हिति वृत्तं सर्वताश्चर्यभूमि गुणी गुणमयस्तस्य नाशस्तन्नाशयिष्यते अतेविहि निर्वाणं शून्यमन्यैर्विकल्पितं जातो नश्वरो मूर्ता कर्ता भोक्ता सुखी बुधा देहमात्रो मलिर्मुक्तो गत्वोर्धमचलः प्रभु स्वाधीन्या दुःखमप्यासीत् सुखं यदि तपस्विनां स्वाधीन सुख सम्पन्ना नासिद्धा सुखिनः कथं कतिपय वाचां गोचरीकृत्य कृत्यं रचितमुचितमुच्चैश्चेतसाञ्चित्तरम्यम् इदमविकलमन्तः सन्ततं चिन्तयन्तः सपदि विपदपेतामाशयन्तुष्यन्ते जिनसेनाचार्यपादस्मरणाधीन चेतसां गुणभद्रवदन्तानां कृतिरात्मानुशासनम्